अष्टत्रिंशः सर्गः जनाक्रोशः तस्यां चिरं वसानायां नाथवत्यामनाथवत् प्रचक्रोशजनः सर्वो धिक्त्वां दशरथं त्विति तेन तत्र प्रणादेन दुःखितं स महीपतिः चिच्छेद जीविते श्रद्धां धर्मे यशसि चात्मनः स निःश्वस्योष्णमैक्ष्वाकस्तां भार्यामिदमब्रवीत् कैकेयी कुशशीरेण न सीता गन्तुमर्हति सुकुमारा च बाला च सततं च सुखोचिता नेयं वनस्य योग्यति सत्यमः गुरुर्मम इयं हि कस्यापकरोति किञ्चित् तपस्विनी राजवरस्य कन्या याचीरमासाद्य जनस्य मध्ये स्थिता विसंज्ञा श्रमणीव काचित् चीराण्यपास्याज्जनकस्य कन्या नेयं प्रतिज्ञा मम दत्तपूर्वा यथा सुखं गच्छतु राजपुत्री वनं समग्रा सह सर्वरत्नैः आजीवनार्हेण मया नृशं सा कृता प्रतिज्ञा नियमेन तावत् त्वया हि बाल्यात् प्रतिपन्नमेतन्न न मां द्रहेद् वेणुमिवात्मपुष्पं रामेण यदि ते पापे किञ्चित् कृतमशोभनम् अपकारः क इह ते वैदेह्यादर्शितोऽथ मे मृगीत्वफुल्लनयना मृदुशीला तपस्विनी अपकारं कमिह ते करोति जनकात्मजा नानुपर्याप्तमेतत्ते पापे रामविवासनं किमेभिः कृपणैर्भूयः पातकैरपि ते कृतैः प्रतिज्ञातं मया तावत् त्वयोक्तं देव शृण्वतां रामं यदभिषेकाय त्वमिहा गतमब्रवीः तत्त्वे तत् समतिक्रम्य निरयं गन्तुमिच्छसि मैथिलीमपि याहि त्वम् ईक्षसे चिरवासिनीम् इतीव राजा विलपन् महात्मा शोकस्य नान्तं स ददष्ट किञ्चित् भृशातुरात्वाच्च पपात भूमौ तेनैव पुत्रव्यसने निमग्नः एवं ब्रुवन्तं पितरं रामः सम्प्रस्थितो वनम् अवाक्षिरसमासीनमिदं वचनमब्रवीत् इयं धार्मिककौसल्या मम माता यशस्विनी वृद्धा चाक्षुद्रशीला च न चत्वां देवगर्हते मया विहीनां वरदप्रपन्नां शोकसागराम् आदृष्टपूर्वव्यसनां भूयः समन्तुमर्हसि पुत्रशोकं यथा नर्चेत् त्वया पूज्येन पूजिता मां हि संचिन्त्ययन्तीयं त्वयि जीवेत् तपस्विनी इमां महेन्द्रोपमं जातकर्धिनीं तथा विधातुं जननीं ममार्हसि यावनस्थे मयि शोककर्षिता न जीवितं न्यस्य यमक्षयं व्रजेत् इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिदशकायां संहितायाम् अयोध्याकाण्डे जनाक्रोशन्नाम अष्टत्रिंशः सर्गः जानकीकान्तस्मरणं जय जय राम राम।